बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गाः तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासे नरायेऽधिरूढाः तदा पर्वते राजते ते धीरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचूरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्ति हरन्तं श्रयामो गुहं तम् लसत् स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्चन्नमाणिक्यमञ्चे समुद्यत् सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणद्धंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनः षट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमानां लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानाम् पुलिन्देशकन्या घना भोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागम् नमस्यामहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लिप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदा षण्मृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चत् कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि सुधास्यन्ति बिम्बाधराणि शसूनो
तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु मयि षट्कटाक्षः सकृत्पातितश्चेद् भवेते दयाशीलकानामहानिः सुताङ्गोद्भवो मेऽसि जीवेति षड्धा जपन्मन्त्रमीशो मुधा जिघ्रते यान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासा करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादशश्चङ्करे मातुरङ्गात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारेश सूनो स्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पिगात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं धृतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपाद् दहच्चिन्दिभिन्दीति मां तर्जयत्सु मयूरं समारुह्य माभैरिति त्वं पुरशक्तिपाणिर्मम याहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्धेन कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनामा हतस्तारकः सिंहवक्त्रश्च दैत्यः ममान्तर्हृदि स्थं मनः क्लेशमेकं न हंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लिप्तबाधं ममाधिं धृतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयार्षः प्रमेहज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणातारकारे द्रवन्ते दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणो दंशकाये च दुष्टाः
तथा व्याधयो बाधकाये मदङ्गे भवच्छक्ति तीक्ष्णाग्रभिन्नासु दूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्द भूमन् जयापारधामन् जयामोघकीर्ते जयानन्दमूर्ते जयानन्द सिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेश सूनो भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्तेन रसः लभेत् स्कन्दसायुज्यमन्तेन रसः षडाननं चन्दनलेपिताङ्गं महोरसं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषद्भुजं द्वादश दिव्यनेत्रं त्रयीतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुध शोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीश पुत्रम् इष्टानदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये ब्रह्मण्यदेवं शरणं प्रपद्ये यश्लोकपञ्चकमिदं पठतीह भक्त्या ब्रह्मण्यदेव विनिवेशित मानस सन् प्राप्नोति भोगमखिलं भुवि यत्यदिष्टम् अन्ते च गच्छति मुदा साम्यमे
स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्रीरुद्रयामले प्रज्ञाविवर्धनाख्यम् श्रीमद्कार्तिकेयस्तोत्रम् सम्पूर्णम्।